स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। नमस्ते गणपतये। त्वमेव प्रत्यक्षं दत्तवसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् ब्रह्मासि त्वं मृतं वच्मि सत्यं वच्मि अवत्तं माम् अवतारम् अवसोदाम् अवदातारम् अवधातारम् अवानुचारो शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवयोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं तैलैवेशति सर्वं जगदिदं तयि प्रत्येति त्वं भो विरापो नलो निलो नभः पञ्चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूतसरो गणादेव पूर्वोच्चार्य वर्णादेव सदनन्तरम् अनुस्वारपदधा अर्धेन सदृतं कारेण रुद्धम् अनस्ताच्चान्त्यरूपम् गदारन्तररूपरूपम् नादसन्धानं संसदासन्धे सैषा गणेश विद्या गणकर्षे गायत्री छन्दा श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं भाषकं कुशधारिणं रजतवर्णं हस्ते बिभ्राणं भूषगध्वजं नक्तं लम्बोदरं शूर्पकर्णकं नक्तवासनं नक्तान्नादलिप्राणं रक्तवस्वैः सुबोधितं भक्तानुकम्पितं देवं जगत्कारणमोचितम् आविर्भूतं च दृष्टादो मृगते पुरुषात्मम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्राणपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवदूताय श्रीवरदमूर्तये नमः हरिः ओम्।